श्रीसुदर्शन कवचम्। प्रसीद भगवन् ब्रह्मन् सर्वमन्त्रज्ञ नारद। सौदर्शनं तु कवचं पवित्रं ब्रूहि तत्त्वतः। नारद उवाच। शृणुष्वेह द्विजश्रेष्ठ पवित्रं परमाद्भुतं सौदर्शनं तु कवचं दृष्टा दृष्टार्थसाधकम्। कवचस्यास्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुप् तथा स्मृतम्। सुदर्शन महाविष्णुर्देवता सम्प्रचक्षते। रां बीजं शक्तिरद्रोक्ता ह्रीं क्रों कीलकमीष्यते। शिरः सुदर्शनः पातु ललाटं चक्रनायकः। घ्राणं पातु महादैत्य रिपुरव्यादृशो मम। सहस्रारः श्रुतिं पातु कपोलं देववल्लभः। विश्वात्मा पातु मे वक्त्रं जिह्वां विद्यामयो हरिः। कण्ठं पातु महाज्वालस्कन्धो दिव्यायुधेश्वरः। भुजौ मे पातु विजयी करौ कैटभनाशनः। षट्कोणसंस्थितः पातु हृदयं धाम मामकं। मध्यं पातु महावीर्यः त्रिनेत्रो नाभिमण्डलम्। सर्वायुधमयः पातु कटिं श्रोणिं महाद्युतिः। सोमसूर्याग्निनयनः उरु पातु च मामकौ। गुह्यं पातु महामायः जानुनी तु जगत्पतिः। जङ्घे पातु ममाजस्रम् अहिर्बुध्न्यः सुपूजितः। गुल्फौ पातु विशुद्धात्मा पादौ परपुरञ्जयः। सकलायुधसम्पूर्णनिखिलाङ्गं सुदर्शन। य इदं कवचं दिव्यं परमानन्ददायिनं। सौदर्शनमिदं यो वै सदा शुद्धः पठेन्नरः। तस्यार्थसिद्धिर्विपुला करस्था भवति ध्रुवम्। कुष्माण्डचण्डभूताधिया ये च दुष्टा ग्रहा स्मृताः। लायन्ते निसम्पीता वर्मणोऽस्य प्रभावतः। कुष्ठापस्मारगुल्माद्या व्याधयः कर्महेतुका। नश्यन्त्येतन्मन्त्रिताम्बुपानात् सप्तदिनावधि। अनेन मन्त्रिता स्मृत्स्नां तुलसीमूलसंस्थितां। ललाटे तिलकं कृत्वा मोहयेत् त्रिजगन्नरः। ॐ बृहस्पतिस्तोत्रम्। ॐ अस्य श्रीबृहस्पतिस्तोत्रमन्त्रस्य गृत्समदऋषिः अनुष्टुप्छन्दः बृहस्पतिर्देवता बृहस्पतिप्रीत्यर्थं जपे विनियोगः। गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः। वागीशोधिषणो दीर्घश्मश्रुपीताम्बरो युवा। सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः। दयाकरः सौम्यमूर्तिः सुरार्च्यः क्रीडमलद्युतिः। लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः। तारापतिश्चाङ्गिरसो वेदवैद्यापितामहः। भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत्। अरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। जीवेद्वर्षशतं मर्त्या पापं नश्यति नश्यति। यः पूजयेद् गुरुदिने पीतगन्धाक्षताम्बरैः। पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं। ब्राह्मणान् भोजयित्वा च पीडा शान्तिर्भवेद् गुरोः। प्रसीद भगवन् ब्रह्मन् सर्वमन्त्रज्ञ नारद। सौदर्शनं तु कवचं पवित्रं ब्रूहि तत्त्वतः। नारद उवाच। शृणुष्वेह द्विजश्रेष्ठ पवित्रं परमाद्भुतम्। सौदर्शनं तु कवचं दृष्टा दृष्टार्थसाधकम्। कवचस्यास्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुप् तथा स्मृतम्। सुदर्शन महाविष्णुर्देवता सम्प्रचक्षते। रां बीजं शक्तिरद्रोक्ता ह्रीं क्रों कीलकमीष्यते। शिरः सुदर्शनः पातु ललाटं चक्रनायकः। घ्राणं पातु महादैत्य रिपुरव्यादृशो मम। सहस्रारः श्रुतिं पातु कपोलं देववल्लभः। विश्वात्मा पातु मे वक्त्रं जिह्वां विद्यामयो हरिः। कण्ठं पातु महाज्वालः स्कन्धो दिव्यायुधेश्वरः। भुजौ मे पातु विजयी करौ कैटभनाशनः। षट्कोणसंस्थितः पातु हृदयं धाम मामकं। मध्यं पातु महावीर्यः त्रिनेत्रो नाभिमण्डलं। सर्वायुधमयः पातु कटिं श्रोणिं महाद्युतिः। सोमसूर्याग्निनयनः उरु पातु च मामकौ। गुह्यं पातु महामायः जानुनी तु जगत्पतिः। जङ्घे पातु ममाजस्रम् अहिर्बुध्न्यः सुपूजितः। गुल्फौ पातु विशुद्धात्मा पादौ परपुरञ्जयः। सकलायुधसम्पूर्णनिखिलाङ्गं सुदर्शन। य इदं कवचं दिव्यं परमानन्ददायिनं। सौदर्शनमिदं यो वै सदा शुद्धः पठेन्नरः। तस्यार्थसिद्धिर्विपुला करस्था भवति ध्रुवम्। कुष्माण्डचण्डभूता धिया ये च दुष्टाग्रहा स्मृताः। लायन्ते निसम्पीता वर्मणोऽस्य प्रभावतः। कुष्ठापस्मारगुल्माद्या व्याधयः कर्महेतुका। नश्यन्त्येतन्मन्त्रिताम्बुपानात् सप्तदिनावधि। अनेन मन्त्रिता स्मृत्स्नां तुलसीमूलसंस्थितां। ललाटे तिलकं कृत्वा मोहयेत् त्रिजगन्नरः।